నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం ఈ వారాహి నవరాత్రులలో వారాహి దేవి యొక్క నామ స్తోత్రాన్ని పఠిద్దాం ఎంతటి అనారోగ్య సమస్య ఉన్నా ఈ వారాహి నామ స్తోత్రాన్ని మూడు మార్లు ఎవరైతే పఠిస్తారో వారి యొక్క అనారోగ్య సమస్యలన్నీ తీరిపోతాయి కనుక ఈ వారాహి వారాహిద్వాదశనామస్ పఠించి వారాహిదేవి యొక్క అనుగ్రహానికి పాత్ర వారాహిద్వాదశనామస్ అయగ్ర్యౌవాచ శృణుద్వాదశనామాని త్యాఘటోద్భవ యర్ణనమాత్రేణ ప్రసన్నా సా భవిష్యతి పంచమీ దండనాథ సంకేత సమయేష్రీ तदा समयसङ्केता वाराही पोत्रिणी शिवा वार्ताली च महासेना प्रज्ञाचक्रेश्वरी तदा हरिग्नि चेति सम्प्रोक्तं नामाद्वादशकं मुने नामद्वादशकाविक्या वज्रपञ्चरमध्यगा सङ्कटे दुःखमाप्नोति न कदाचन मानवा एतैर्नामाभिरभ्रस्ता सङ्केतां बहुतुष्टुवु तेषामनुग्रहर्ताय प्रचचाला च सा पुना इति ब्रह्माण्डपुराणे ललितोपाख्याने श्रीवराहि द्वादश नोमस्तोत्रं सम्पूर्णम् अयग्र्य तस्या देव्या घटोद्भवा यदा कर्णनमात्रेण प्रसन्ना सा भविष्यति पञ्चमी च सङ्केता समयेश्वरी तदा समयसङ्केता वाराही पौत्रिणी शिवा वार्ताली च महासेन प्रज्ञाचक्रेश्वरी तदा हरिग्नि चेति सम्प्रोक्तं नामाद्वादशकं मुने नामद्वादशकाभिख्या वज्रपञ्चरमध्यगा सङ्कटे दुःखमाप्नोति न कदाचन मानवा एतैर्नामाभिरभ्रस्ता सङ्केतां बहुतुष्टुवो तेषामनुग्रहर्ताय प्रचचाला च सा पुना इति ब्रह्माण्डपुराणे ललितोपाख्याने श्रीवराहि द्वादश नोमस्तोत्रं सम्पूर्णम् अयग्र्य उवाचा शृणुद्वादशनामानि तस्या देव्या घटोद्भवा यदा कर्णनमात्रेण प्रसन्ना सा भविष्यति पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी तदा समयसङ्केता वाराही पौत्रिणी शिवा वार्ताली च महासेना प्रज्ञाचक्रेश्वरी तदा हरिग्नि चेति सम्प्रोक्तं नामाद्वादशकं मुने नामद्वादशकाभिख्या वज्रपञ्चरमध्यगा सङ्कटे दुःखमाप्नोति न कदाचन मानवा एतैर्नामाभिरभ्रस्ता संकेताम् बहुतुष्टुवो तेषामनुग्रहर्ताया प्रचचाला च सा पुना इति ब्रह्माण्डपुराणे ललितोपाख्याने श्रीवराहि सम्पूर्णम्